पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। धन्यवादः महोदय। उत्तमं, महान् सन्तोषः। इदानीम् अहं शेर् करोमि। वयं रघुवंशं पठन्तः स्मः। अत्र दिलीपः गुरोः वसिष्ठस्य अनुग्रहवचनात् मार्गदर्शनात् नन्दिन्याः सेवां पत्न्या सह करोति। कीदृशसेवां सः कृतवान् अथवा कुर्वन् आसीत् इति वयं पूर्वतनश्लोकेषु वयं दृष्टवन्तः। 21 दिनानि गतानि ईदृशसेवायां। 22तमे दिने एका घटना जाता। नन्दिनी कामधेनुः पुत्री वसिष्ठस्य होमधेनुः दिलीपस्य सेवाभक्तिं परीक्षितुम् इष्टवती। अतः सा किं कृतवती, अत्र गंगा नद्याः एक प्रपातः, जलपातः, तस्य समीपे एक गुहा, हिमालय पर्वते विद्यमान गुहां सा प्रविष्टवती। तत्र निरूढशष्पाणि सन्ति। यदा सा तत्र प्रविष्टवती अथवा तृणानि खादन्ती आसीत्, तस्मिन् समये एकः सिंहः तस्य उपरि आक्रमणं कृतवान्। तद् दृष्ट्वा एषः चकितः जातः। अनन्तरं सः तस्य रक्षणं कर्तुम् इष्टवान् धेनोः। अतः सः तस्य तूणीरात् एकं बाणं स्वीकृत्य तं सिंहं मारयितुम् इष्टवान्। ततो मृगेन्द्रगामी वदाय वद्यस्य शरं शरण्यः जाताभिषङ्गो नृपतिर्निषङ्गात् उद्धर्तुम् ऐच्छत् प्रसभोद्रधारिः। सः एकं बाणं तस्य सिंहस्य उपरि क्षेपितुम् इष्टवान्। अतः एकं बाणम् उद्धर्तुम् इष्टवान् इति पूर्वतनश्लोके वयं दृष्टवन्तः। अत्र कविः किं वर्णयति इति वयं पश्यामः। अहं श्लोकं वदामि। तमार्यगृह्यं निगृहीतधेनुर्मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितमात्मवृत्तौ सिंहोरुसत्वं निजगाद सिंहः। पुनः एकवारं पठामि। तमार्यगृह्यं निगृहीतधेनुः मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितमात्मवृत्तौ सिंहोरुसत्वं निजगाद सिंहः। अत्र पदविभागं कुर्मः। तम् आर्यगृह्यं निगृहीतधेनुः मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितम् आत्मवृत्तौ सिंहोरुसत्वं निजगाद सिंहः। अत्र सन्धि पश्यामः चेत्
तमार्य गृह्यं निगृहीत गृह्यम् अत्र एक अनुस्वारसन्धिः अस्ति निगृहीत धेनुः अत्र विसर्गस्य स्थाने रेपादेशः मनुष्यवाचा मनुवंशकेतुं विस्माययन् विस्मितमात्मवृत्तौ सिंह उरुसत्वं सिंह उरु अत्र गुणसन्धिः अस्ति अकार उकारयोः गुण सिंहोरुसत्वं निजगाद सिंहः अस्तु अनन्तरम् अत्र पाटलवर्णे दर्शितपदानि समस्तपदानि कः अर्थः इत्युक्ते सिंहः मनुष्यवाचा निजगाद उवाच उक्तवान् सिंहः मनुष्यवाचा उक्तवान् तत् पूर्वं किं जातं दिलीपः सिंहं मारयितुं तस्य बाणं स्वीकर्तुं सः इष्टवान् किन्तु हस्तः स्थगितः सः बाणं स्वीकर्तुं न शक्तवान् स्थगितः जातः स्तब्धः हस्तः स्तब्धः तस्य आत्मवृत्तौ वृत्तिः स्टेटस् कः इत्युक्ते तस्य हस्तः इदानीं कार्यं न करोति अङ्गुली कार्यं न करोति अतः तेन कारणेन सः विस्मितः चकितः किं जातम् इति पुनः सिंहः अपि एक मृगः सिंहः तद् मनुष्यवाचा वदति तद् पुनः पूर्वमेव सः चकितः एतत् श्रुत्वा सः पुनः चकितः जातः अनन्तरं सः सिंहः कीदृशः इत्युक्ते इदानीं सः निगृहीतः धेनुः नन्दिन्याः उपरि सः आक्रमणं कृतवान् अस्ति तस्य इदानीं निगृहीतः धेनुः इदानीं तेन निगृहीतः धेनुः तस्य वशे अस्ति इदानीं तादृशः सिंहः इदानीम् अत्र दिलीपः अस्ति तं विस्माययति सः दिलीपः विस्मायति कारणं किं सः मनुष्यवाचा वदति इति कारणात् सिंहः तं विस्माययति किन्तु सः स्वयं दिलीपः विस्मितः कारणं तस्य करः कार्यं न करोति चित्रवत् सः अस्ति इदानीम् अतः सः पुनः दिलीपः कीदृशः अस्ति इति अपि अत्र कविः वर्णयति सः आर्यगृह्यम् आर्ये इत्युक्ते उत्तमानां सज्जनानां गृह्यं पक्षपाती गृह यत् गृह्य भवति तस्य अतः अर्थः कः इत्युक्ते गृहे भव इति अर्थे भवति अतः अत्र पक्षपाती सज्जनानां पक्षपाती तेषां पक्षे सः तिष्ठति अनन्तरं सः मनुवंशकेतुः सूर्यवंशः रघुवंशः इति वदामः सूर्यवंशः इति वदामः इक्ष्वाकुवंशः इति वदामः मनुवंशः सर्वं रामवंशः एव मनोः वंशः मनुवंशः तत्र मनुवंशस्य केतुः इत्युक्ते फ्लाग् अत्र मनुवंशस्य श्रेष्ठः अनन्तरं तस्य एक आभरणं तादृशः दिलीपः तं एषः विस्माययन् सिंहः वदति सिंहः किं वदति इति अग्रिमश्लोके वयं पश्यामः
अत्र सिंहः वदति। इदानीम् अनन्तरं एतस्य विषये दिलीपस्य विषये पुनः कविः वदति सः सिंहोरुसत्वं। सिंह इव तस्य बलं महाबलः उरुसत्वम्। उरु इत्युक्ते बहु इति अर्थे, महत् इति अस्ति। सत्वम् इत्युक्ते बलं, महत् बलं। तदपि सिंह एव बलवान् सः, तादृशः। अनन्तरं तं सिंहः उवाच, तं कीदृशं तम् अत्र मनुवंशकेतुं तं दिलीपम्। अनन्तरं सिंहोरुसत्वं तं दिलीपम्। आत्मवृत्तौ विस्मितं तं दिलीपम्। आत्मवृत्तिः इति सेल्फ स्टेटस्। इदानीं कीदृशम् अस्ति, तस्य करः कार्यं न करोति, ईदृशं कदापि न अभवत्। पराक्रमी सः, इदानीं किमपि कर्तुं न शक्नोति। तं दिलीपं सिंहः, कीदृशसिंहः, गृहीतः, धेनोः उपरि आक्रमणं कृतः सिंहः वदति। कथं वदति इत्युक्ते मनुष्यवाचा वदति। अतः तदपि पुनः दिलीपस्य आश्चर्यकारणं भवति। एतदेव अस्मिन् श्लोके उक्तमस्ति। प्रतिपदार्थमध्ये गृह्यः इत्युक्ते एक तद्धितः, गृह प्लस् गृह्य। अत्र आर्यगृह्यम् इति अस्ति। तम् आर्यगृह्यम्। आर्य इत्युक्ते सज्जनः, आर्याणां गृह्यम् इत्युक्ते आर्याणां पक्षपाती, तेषां पक्षे सः तिष्ठति इति अर्थे। गृह्य इत्युक्ते सामान्य अर्थं स्वीकुर्मः, गृहे भव इति गृह्यः, यत् तद्धितप्रत्ययः। स्वस्य करस्य स्तम्भनेन दिलीपः विस्मितः, चकितः। अनन्तरं पुनः सः चकितः, कारणं सिंहः मनुष्यवाचा वदति इति पुनः इतोपि विस्मितः, डब्लि पर्प्लेक्स्ड्, वेरि पस्ल्ड्। निजगात इत्युक्ते गद् धातु, निजगात लिट्, निजगात भूतकालार्थे। उक्तवान्, उवाच, अकथयत् इति अर्थे भवति। आर्यगृह्यं, सज्जनपक्षपाती। केतुः इत्युक्ते झण्डा, फ्लाग्। अत्र तु तस्य भूषणम् अथवा श्रेष्ठः इति अर्थे भवति। मनुवंशकेतुः, मनुकुले श्रेष्ठः, मनुवंशस्य चिह्नं। केतुः एक चिह्नमपि, ऐडेण्टिटि, चिह्नम्। उरु बहु महत् विपुलम्, उरुसत्वं, सत्वम् इत्युक्ते बलं। विस्माययन् पदम्। अत्र वि उपसर्गे स्मी धातु। स्मी इत्युक्ते हसने, किञ्चित् ईषद् हसने, स्मैल्। स्मी धातुतः एव आङ्ग्ल स्मैल् इति पदम् आगतम्। अत्र निच् अनन्तरं शत्रु, निच् अनन्तरं शत्रु। विस्माययति, अत्र निच् प्रेरणा अस्ति, तदनन्तरं तत्र शत्रु। विस्माययत् प्रातिपदिकं, तद् विस्माययन् भवति, भवत् भवान् भवति, तादृशम्। विस्मयते अनिच्, विस्माययति निच्। निच् मध्ये कीदृशविषये इत्युक्ते वयं पठितवन्तः एव। धातुः, पाठे उक्तधातुः परस्मैपदी भवतु, आत्मनेपदी भवतु, सामान्यतया निच् उभयपदी भवति। किन्तु सन्मध्ये अत्र पाठे परस्मैपदी भवति चेत् सन् धातु अपि परस्मैपदी भवति, आत्मनेपदी चेत् आत्मनेपदी भवति। केवलं चतुर्नामेव अत्र एक अन्यरीत्या भवति, तदपि वयं दृष्टवन्तः। अत्र विस्माययन् इति शत्रुदन्तम् अस्ति इति कारणात् परस्मैपदीरूपं विस्माययति
निच् निच् इत्युक्ते प्रेरणा विस्मितः चकितः पुनः स्मी एव धातु अत्र इक्त प्रत्ययः अतः इक्त प्रत्ययेन कारणात् कृदन्तः चकितः अन्वयः पुस्तके दत्तमस्ति अहं पठामि निगृहीतधेनुः सिंहः आर्यगृह्यं मनुवंशकेतुं सिंहोरुसत्वम् आत्मवृत्तौ विस्मितं तं मनुष्यवाचा विस्माययन् निजगात अन्वये कथं वयम् आनयामः इत्युक्ते अन्वये रचना द्वारा वयम् आनयामः अत्र पुस्तके दत्तम् इति कारणात् अत्र उट्टङ्कितं निगृहीतधेनुः सिंहः सिंहस्य विशेषणं निगृहीतधेनुः इदानीम् आर्यगृह्यं मनुवंशकेतुं सिंहोरुसत्वं सर्वं दिलीपस्य विशेषणम् अनन्तरं विस्मितं तदपि दिलीपः तं दिलीपः अनन्तरं विस्माययन् कुत्र अन्वयति इत्युक्ते मनुष्यवाचा विस्माययन् कः विस्मायति सिंहः विस्मायति कं विस्मायति दिलीपं विस्मायति अतः ईदृशं वयं किञ्चित् प्रश्नं पृष्ट्वा एकवारं पुनः वदामः चेत् अर्थः सम्यक् स्फुरति एव निगृहीतधेनुः सिंहः सिंहः इदानीम् आक्रमणं कृतवान् अस्ति धेनुः तस्य वशे अस्ति इदानीं तादृशः सिंहः मनुष्यवाचा अत्र दिलीपं विस्माययन् निजगात उवाच उक्तवान् सः दिलीपः कीदृशः सः आर्यगृह्यम् आर्याणां सज्जनानां पक्षपाती तेषां पक्षे तिष्ठति अनन्तरं मनुवंशस्य केतुः तस्य सः महाबलिष्ठः सिंहोरुसत्वं सिंह एव बलं तस्य अस्ति अनन्तरम् इदानीं सः स्वयं चकितः अस्ति विस्मितः अस्ति कारणं तस्य आत्मवृत्तिः स्वस्य वृत्तिः इदानीं किं पैरलैस्ड् तदेव स्वस्य वृत्तिः पूर्णतया पैरालिसिस् न हस्तः पैरलैस्ड् कार्यं न करोति तादृशः तं दिलीपं सिंहः मनुष्यवाचा वदति स्म अस्तु इदानीं तात्पर्यं पुस्तके दत्तमस्ति अहं तात्पर्यं पठामि भवन्तः शृण्वन्तु अत्र किमपि सन्देहः अस्ति वा सन्देहः अस्ति चेत् कृपया पृच्छतु एकपदार्थे किमपि एकपदम् अत्र अहं न अवगच्छामि तस्य विवरणम् आवश्यकम् इति चिन्तयति चेत् वदतु अनन्तरं यदा वयं पूर्णतया अत्र विद्यमान समस्तपदानां विषये विग्रहमपि पश्यामः चेत् इतोपि स्पष्टं भवति अनन्तरम् इदानीं तात्पर्यं पठामि पुस्तके अस्ति कृपया पुस्तकं स्वीकुर्वन्तु पुटसङ्ख्या आङ्ग्लपुस्तके 102 सर्वे कृपया तमिळ् पुस्तके 133 पाठः पञ्चमः पाठः अस्तु अहं पठामि यदा दिलीपस्य बाहुः स्तब्धः अभवत् तदा सः बहु विस्मितः तस्मिन् एव समये सिंहः मनुष्यवचनेन दिलीपम् उद्दिश्य अकथयत् सिंहः मनुष्यवाचा यत् अवदत् तत् श्रुत्वा राजा नितराम् आश्चर्यचकितः अभवत् इदानीम् अन्वयरचनां कुर्मः अत्र क्रियापदं निजगाद इत्युक्ते उवाच लिट् भूतकाले भवति निजगाद
कः निजगाद कः उवाच कः उक्तवान् सिंहः कर्तृपदं सिंहः कीदृशः सिंहः निगृहीतधेनुः गृहीतः निगृहीतः गृहीतः धेनुः इदानीं सिंहेन गृहीतः अस्ति निगृहीतेन सम्यक् अधः सः उपरि अस्ति धेनुः अधः अस्ति इति अर्थे निगृहीतः धेनुः अत्र यद्यपि धेनुः स्त्रीलिङ्गपदम् एतद् बहुव्रीहि इति कारणात् निगृहीतधेनुः पुल्लिङ्गपदं तद् कुत्र अन्वेति सिंहम् अन्वेति सिंहस्य विशेषणं सिंहः पुल्लिङ्गे इति कारणात् तस्य विशेषणमपि पुल्लिङ्गे भवति यद्यपि निगृहीतधेनुः तद् स्त्रीलिङ्गम् इति न वदन्तु एतत् पुल्लिङ्गपदं कारणं बहुव्रीहि बहुव्रीहि किं करोति अत्र बहुव्रीहि सर्वदा विशेषणं भवति तस्य विशेषणम् एकः विशेष्यः अस्ति विशेष्यस्य लिङ्गं स्वीकरोति अनन्तरं कः सिंहः कः निजगाद सिंहः निजगाद कीदृशः सिंहः निगृहीतधेनुः तादृशः सिंहः पुनः कीदृशः विस्माययन् सः निच् सः कारयति कस्य कृते कारयति दिलीपस्य कृते कारयति किं कारयति आश्चर्यं कारयति कथं कारयति कया विस्माययन् मनुष्यवाचा विस्माययन् कं विस्माययन् तं दिलीपं तं पदमस्ति अत्र तं दिलीपं विस्माययन् पुनः तस्य विशेषणं कस्य दिलीपस्य कीदृशं तं सिंहोरुसत्वं तस्य बलं सिंह इव अस्ति तादृशः बलिष्ठः पुनः कीदृशं मनुवंशकेतुं मनुवंशे श्रेष्ठः मनुवंशकेतुं पुनः कीदृशः आर्यगृह्यम् आर्याणां पक्षपाती आर्याणां विषये तस्य यत् प्रीतिः अस्ति तादृशः पुनः कीदृशं विस्मितं स्वयं विस्मितः अस्ति तादृशः तादृशं दिलीपं कुत्र विस्मितम् आत्मवृत्तौ स्वस्य वृत्तौ तस्य वृत्तिः इत्युक्ते स्टेटस् तत्र विस्मितः इदानीं एतद् स्पष्टं भवति एव इदानीं किञ्चित् पदविश्लेषणं कुर्मः पदविश्लेषणे पदानां विषये परिचयः भवति प्रतिपदार्थं वयं दृष्टवन्तः अस्तु पदविश्लेषणनिमित्तमपि श्लोकस्य आवश्यकता अस्ति अस्तु अत्र तद् तं पदमस्ति अत्र श्लोके तद् प्रातिपदिकं तद् तकारान्तः तद् शब्दः पुल्लिङ्गे द्वितीयविभक्ति एकवचनं तदेव तं भवति आर्यगृह्यम् आर्यगृह्य शब्दः अकारान्तः पुल्लिङ्गः आर्यगृह्य शब्दः द्वितीया विभक्ति एकवचनं निगृहीतधेनुः प्रातिपदिकं निगृहीतधेनु उकारान्तः पुल्लिङ्गः निगृहीतधेनु शब्दः प्रथमा विभक्ति एकवचनं मनुष्यवाचा प्रातिपदिकं मनुष्यवाच् अतः चकारान्तः स्त्रीलिङ्गः मनुष्यवाच् शब्दः तृतीया विभक्ति एकवचनं वाच् शब्दः स्त्रीलिङ्गः मनुष्यवाचा तृतीया मनुष्यवाचा मनुष्यवाक् प्रथमा विभक्ति भवति अत्र मनुष्यवाचा तृतीया विभक्ति एकवचनम् अनन्तरं मनुवंशकेतु प्रातिपदिकम् उकारान्तः पुल्लिङ्गः
एतत् सर्वं दिलीपस्य विशेषणम्, अतः पुल्लिङ्गः। उकारान्तः पुल्लिङ्गः मनुवंशकेतुशब्दः द्वितीयविभक्ति एकवचनं। विस्माययन् प्रातिपदिकं विस्माययत् सत् सत्तन्तपदम्, अतः अत्र प्रातिपदिकं विस्माययत्। तकारान्तः पुल्लिङ्गः विस्माययत् शब्दः प्रथमाविभक्ति एकवचनम्। अनन्तरं विस्मितं विस्मितशब्दः तद् युक्तशब्दः। अकारान्तः पुल्लिङ्गः विस्मितशब्दः द्वितीयविभक्ति एकवचनम्। एतत् सर्वं पुल्लिङ्गे कारणं कः विस्मितः? दिलीपः विस्मितः, अतः एतत् पुल्लिङ्गपदम्। आत्मवृत्तौ प्रातिपदिकम् आत्मवृत्ति। अतः इकारान्तः स्त्रीलिङ्गः आत्मवृत्तिशब्दः सप्तमी एकवचनम्। आत्मवृत्तौ सप्तमी एकवचनम्। अनन्तरं सिंहोरुसत्वं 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 पुनः दिलीपस्य विशेषणं पुल्लिङ्ग सिंहोरुसत्व। अकारान्त पुल्लिङ्ग सिंहोरुसत्व शब्दः द्वितीयविभक्ति एकवचनम्। अनन्तरं निजगाद नी एक उपसर्गः। अनन्तरं गद् इति धातुः, तस्य परस्मैपदी धातुः। तस्य एतद् लिट् प्रयोगः गगाद डब्लिङ्ग् भवति। प्रथमपुरुष एकवचनं लिट् लिट् अपि भूतकालः। अनन्तरं सिंहः अकारान्तः पुल्लिङ्गः सिंहशब्दः प्रथमाविभक्ति एकवचनम्। अत्र किमपि सन्देहः अस्ति वा? अस्तु, सन्देहः नास्ति चेत् वयं किं कुर्मः, अत्र विद्यमान समस्तपदानां विषये पश्यामः। आर्यगृह्यम् आर्याणां गृह्यः आर्यगृह्यः षष्ठी तत्पुरुषः। अनन्तरम् अत्र द्वितीयविभक्ति अस्ति इति कारणात् तम् आर्यगृह्यः तम् आर्यगृह्यम्। निगृहीतधेनुः निगृहीता धेनुः येन सह बहुव्रीहि। निगृहीतधेनुः धेनुः स्त्रीलिङ्गपदम् इति कारणात् निगृहीता धेनुः। अनन्तरं तस्य एक कन्वर्षन् कनेक्ट् करोति। कुत्र कनेक्ट् करोति? सिंहस्य सिंह पुल्लिङ्गपदम्, अतः अर्थः सिंहं प्रति गच्छति, धेनुमध्ये न तिष्ठति, निगृहीतमध्ये न तिष्ठति इति कारणात् बहुव्रीहि। यदा बहुव्रीहि भवति चेत् तद् समस्तपदं कस्य लिङ्गं स्वीकरोति? विशेष्यस्य लिङ्गं स्वीकरोति। विशेष्य इदानीं पुल्लिङ्गः सिंहः पुल्लिङ्गः, अतः एतत् पुल्लिङ्गरूपम् आनेतव्यं। तद् पुल्लिङ्ग इति कथं वयं सूचयामः? अत्र येन सह तद् पुल्लिङ्गम् इति सूचयति। निगृहीता धेनुः येन सह, अत्र येन सह तत्र एव एक ट्रान्सिशन् दर्शयति। नो चेत् धेनुः स्त्रीलिङ्गपदमेव। इदानीं स्त्रीलिङ्गतः पुल्लिङ्गपदे एक पद्धत्या वयं परिवर्तनं कुर्मः, ट्रान्सिशन्। अतः निगृहीता धेनुः येन सह इदानीं पुल्लिङ्गः प्रति आगतः शब्दः निगृहीतधेनुः, तद् पुल्लिङ्गपदम्। यदा वयं काव्यं पठामः तदा अस्माकं सन्धिज्ञानं दृढीकरणं भवति। अनन्तरं समासविषयक सर्वदा समस्तपदानि सन्ति एव, तस्य विषये विग्रहवाक्यम् अनन्तरं कीदृशसमास, अतः समासज्ञानं दृढीकरणं भवति। तदनन्तरं तत्र कृदन्तप्रयोगाः भवन्ति, तद्धित अन्तपदानां एतद् प्रयोगः भवति।
अतः वयं तद्धितविषये ज्ञानं प्राप्नुमः, कृतन्तविषये वयं ज्ञानं प्राप्नुमः। तदनन्तरं तत्र अलङ्कारः भवति, अलङ्कारविषये वयं ज्ञानं प्राप्नुमः। शब्दालङ्कारः भवतु अथवा अर्थालङ्कारः भवतु। तदनन्तरम् अत्र वृत्तं भवति, छन्दः भवति। अतः कीदृशछन्दे श्लोकः रचितः इति ज्ञानं भवति। अतः पूर्णज्ञानम् आवश्यकं चेत्, तस्य दृढीकरणम् आवश्यकं चेत् काव्यपठनम् आवश्यकं। काव्यपठनम् इत्युक्ते श्लोकानां पठनं, रामायण रघुवंशस्य पठनम्, अथवा एतद् शिशुपालवधं, माघस्य शिशुपालवधम्, अथवा कालिदासस्य अन्येकमपि अस्ति महाकाव्यं, तदपि कुमारसम्भवं, तदपि वयं पठितुं शक्नुमः। अथवा भारवेः किरातार्जुनीयम्, अथवा श्रीहर्षस्य नैषधीयचरितम्। अरे उत्तमानि। अनन्तरम् एतस्य अभिज्ञानशाकुन्तलम् इति एकं नाटकमपि अस्ति कालिदासस्य। एतत् सर्वं वयं पठामः चेत् तदनन्तरं संस्कृतव्याकरणं सर्वं सन्धिः, समासः, अन्य विभक्ति सर्वम् अस्माकं DNA मध्ये गच्छति। अस्तु। इदानीं मनुष्यवाचा, मनुष्याणां वाक्, वाक् प्रथमाविभक्ति एकवचनं वाक्, प्रातिपदिकं वाच्, वाच् चकारान्तपदं भवितुं न अर्हति, अतः तद् परिवर्तनं भवति। अतः मनुष्याणां वाक्, मनुष्यवाक्, तद् षष्ठी तत्पुरुषः। किन्तु अत्र मनुष्यवाचा इति अस्ति, अतः तृतीया एकवचनम् इति दर्शनीयम्। अत्र वाक् स्त्रीलिङ्गपदम्, अतः तृतीया तया इति सूचनीयम्। पुल्लिङ्गे भवति चेत् तेन इति वयं सूचयामः। अत्र मनुष्याणां वाक् स्त्रीलिङ्ग इति कारणात् उचित एतद् लेबलिङ्ग् करणीयं। तृतीया लेबल् तया एकवचनम्, अतः मनुष्यवाक् तया मनुष्यवाचा। अनन्तरम् अन्य एकमस्ति मनुवंशकेतुं, मनोः वंशः मनुवंशः षष्ठी तत्पुरुषः, मनुवंशस्य केतुः मनुवंशकेतुः पुनः षष्ठी तत्पुरुषः। किन्तु पदं केतुम् अस्ति, अतः मनुवंशकेतुः कमा तम्, द्वितीय एकवचनं, तदपि पुल्लिङ्गपदम् इति कारणात् तम् इति वयं सूचयामः। अनन्तरम् आत्मवृत्तौ समस्तपदम्, आत्मनः वृत्तिः, आत्मनः, आत्मा आत्मन् प्रातिपदिकम्, अतः षष्ठी एकवचनरूपम् आत्मनः, अतः एतत् षष्ठी तत्पुरुषः आत्मनः। वृत्तिः, वृत्तिः स्त्रीलिङ्गपदम्। इदानीम् आत्मवृत्तौ सप्तमी एकवचनं, वृत्तिः स्त्रीलिङ्गपदम् इति कारणात् लेबल् अपि स्त्रीलिङ्गे भवितव्यं। तस्यां, पुल्लिङ्गे भवति चेत् तस्मिन् इति लिखामः। इदानीम् अत्र स्त्रीलिङ्गे इति कारणात् आत्मवृत्तिः कमा तस्याम्, एतद् लेबलिङ्ग् सिस्टम् एव। अत्र कलर् कोड् कुर्मः किल, तादृशम् अत्र एक विभक्ति कोड्। अतः आत्मवृत्तिः तस्याम् इति लिखामः चेत् आत्मवृत्तौ इति भवति। तद् सूचनार्थम् आत्मवृत्तौ कथं, सर्वं विग्रहवाक्यं कथं लेखनीयम् एक पद्धतिः अस्ति, तदेव वयं पुनः पुनः कुर्मः चेत् तद् बहु परिचितः भवति। अनन्तरं सिंहोरुसत्वम्, उरुसत्वः, तद् स्वीकुर्मः। कारणम् अत्र सिंह अस्ति, उरु अस्ति, सत्त्व अस्ति। उरुसत्वं यस्य सः उरुसत्वः बहुव्रीहि। उरु इत्युक्ते बहु इति अर्थे, महत् इति अर्थे, विपुलम् इति अर्थे। सत्वं यस्य, सत्वम् इत्युक्ते बलम्। उरुसत्वं यस्य सः उरुसत्वः बहुव्रीहि, कुत्र गच्छति, तद् दिलीपं प्रति गच्छति। सिंहः इव उरुसत्वः, सिंहोरुसत्वः। अत्र एक उपमानमस्ति, सिंहः इव उपमानमस्ति। अतः एतद् कर्मधारयः, सिंहः इव उरुसत्वः, सिंहोरुसत्वः उपमान पूर्वपद कर्मधारयः।
इदानीं सिंहोरुसत्वः इति वयं प्राप्तवन्तः। सिंहोरुसत्वम् इति पदम् अत्र श्लोके अस्ति, अतः किं कुर्मः, विभक्ति लेबलिङ्ग्, सिंहोरुसत्वः कमातं सिंहोरुसत्वम् एकरीत्या भवति। अन्यरीत्यापि विग्रहवाक्यं वयं लेखितुं शक्नुमः। सिंहस्य इव उरुसत्वं यस्य सः सिंहोरुसत्वः बहुव्रीहि। अनन्तरं सिंहोरुसत्व कमातं सिंहोरुसत्वम्। अत्र बहुव्रीहि उपमानपूर्वपदकर्मधारे तादृशम् अपि वयं लेखितुं शक्नुमः। अथवा सिंहस्यैव उरुसत्वं यस्य सः सिंहोरुसत्वः इति बहुव्रीहि, साक्षात् बहुव्रीहि, ईदृशमपि वयं लेखितुं शक्नुमः। अत्र किमपि सन्देहः अस्ति वा? सन्देहः नास्ति चेत् अत्र अग्रे गच्छामः। अलङ्कारः अनुप्रासः, अर्थालङ्कारः अत्र नास्ति, किन्तु एकैकपदम् अर्थगर्भितपदानि प्रयुक्तानि सन्ति, किन्तु अर्थ अलङ्कारः इति अलङ्कारः नास्ति, अनुप्रासः अस्ति। गृह्यं सर्वं पश्यामः चेत् विस्माययन् विस्मित अनुप्रासः अस्ति। सर्वदा सामान्यतया महाकाव्येषु एकैकश्लोकं पश्यामः चेत् अनुप्रासः भवति एव, तादृशमेव पदानां चयनं भवति, अनुप्रासः अस्ति, अन्य अर्थालङ्कारः नास्ति। पुनः अत्र वृत्तम् उपजाति, कारणं प्रथमचरणम् अथवा पादं पश्यामः चेत् तम् आर्य त ह्रस्व इति कारणात् लघुसंज्ञां प्राप्नोति। आरम्भे लघुसंज्ञा 21 अक्षराणि भवन्ति, तादृश एक छन्दः वृत्तं। तत्र आरम्भ अक्षरं लघु इति कारणात् उपेन्द्रवज्र। अनन्तरं पुनः मनुष्यवाचा, अत्र पुनः मकारः ह्रस्व इति कारणात् लघुसंज्ञां प्राप्नोति, लघु इति कारणात् पुनः उपेन्द्रवज्र। अनन्तरं विस्माययन्, यद्यपि वि ह्रस्वः परे एक संयुक्त अक्षरम् अस्ति इति कारणात् गुरुसंज्ञां प्राप्नोति। प्रथम अक्षरं गुरु इति कारणात् अत्र इन्द्रवज्र। विस्माययन् विस्मितम् आत्मवृत्तौ सिंहोरुसत्वं, सिंहः सि अनन्तरम् एक अनुस्वारः अस्ति, अतः एतदपि गुरुसंज्ञां प्राप्नोति, अतः इन्द्रवज्र। उपेन्द्रवज्र उपेन्द्रवज्र इन्द्रवज्र इन्द्रवज्र मिश्रणम् इति कारणात् उपजातिवृत्तम्। अत्र किमपि सन्देहः अस्ति वा? सन्देहः नास्ति चेत् वयम् अग्रिमश्लोकं प्रति गच्छामः। अग्रिमश्लोके इदानीं पूर्वतनश्लोके वयं किं दृष्टवन्तः? सः वदति इति एव वयं दृष्टवन्तः, सिंहः वदति इति। अत्र सिंहः किं वदति इति कविः वर्णयति। एकवारम् अहं श्लोकं पठामि। कैलासगौरं वृषमारुरुक्षोः पादार्पणानुग्रहपूतपृष्ठम् अवेहि मां किङ्करमष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम्। पुनः अहं पठामि। कैलासगौरं वृषमारुरुक्षोः पादार्पणानुग्रहपूतपृष्ठम् अवेहि मां किङ्करमष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम्। प्रथम स्टेप् किं? पदविभागः। अतः इदानीं पदविभागं कुर्मः। कैलासगौरं वृषम् आरुरुक्षोः पादार्पणानुग्रहपूतपृष्ठम् अवेहि मां किङ्करम् अष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रम्। अत्र पाटलवर्णेन उत्तङ्गितानि पदानि समस्तपदानि। कैलासगौरम् एक समस्तपदं, पादार्पणानुग्रहपूतपृष्ठं बृहत् समस्तपदम्, अनन्तरम् अष्टमूर्तेः समस्तपदं, कुम्भोदरं समस्तपदं। यद्यपि नाम
तस्य एकसमस्तपदम् इति वयं स्वीकुर्मः। अनन्तरं निकुम्बमित्रं तदपि एकसमस्तपदम्। अत्र सन्धि इति पश्यामः चेत् एक अनुस्वारसन्धि अस्ति, कैलासगौरम् अनुस्वारसन्धि। वृषमारुरुक्षोपादार्पण अत्र एक उपद्मानीयसन्धि अस्ति। आरुरुक्षोः परे एक पकारः अस्ति इति कारणात् विसर्गः उपद्मानीयः भवति। यद्यपि विसर्गः अत्र भवति तस्य उच्चारणम् उपद्मानीये भवति। अनन्तरं माम् अनुस्वारसन्धि। किङ्करम् अष्टमूर्तेः अष्टमूर्ते कुम्भोदरम् अत्र जिह्वामूलीयसन्धि। कारणं विसर्गात् परे क अस्ति, अतः विसर्गस्य स्थाने जिह्वामूलीय आदेशः। यद्यपि विसर्गः अत्र उट्टङ्कितः तस्य उच्चारणं जिह्वामूलीयः। अनन्तरं कुम्भ उदरम् अत्र गुणसन्धि, अकार उकारयोः गुणप्राप्तिः ओ इति नाम निकुम्भमित्रम्। अस्तु, इदानीं किञ्चित् अर्थं पश्यामः। कविः किं वर्णयति इति पश्यामः। पूर्वस्मिन् श्लोके उक्तमस्ति सिंहः उवाच, सिंहः उक्तवान् इति। इदानीं सिंहः वदति, जानीहि अवेहि, भवान् जानातु, त्वं जानीहि इति वदति। किं वदति इत्युक्ते मम नाम कुम्भोदरः, अहं सिंहः वदति, अहं सिंहः इति न चिन्तयतु, मम नाम कुम्भोदरः, अहं निकुम्भमित्रं, निकुम्भस्य मित्रं, मम मित्रं निकुम्भः। अनन्तरम् अहं कः? अहं किङ्करः। किङ्करः इत्युक्ते शिवस्य सेवकः। अहं किङ्करः, पुनः अष्टमूर्तेः, अष्टमूर्ति इत्युक्ते शिवः, अहं शिवस्य किङ्करः, शिवस्य सेवकः। अनन्तरं सः वदति, अहं सामान्यः इति न चिन्तयतु, अहं सामान्यः न। शिवः किं करोति, यदा तस्य वाहनं नन्दी अस्ति, वृषभं, वृषभस्य उपरि आरोहणं करोति। कारणं वृषभः तु बहु उन्नतः भवति, अतः तस्य उपरि आरोहणम् इत्युक्ते तस्य एक स्टेप् आवश्यकम्। अतः अहं किं करोमि, मम पृष्ठभागं समर्पयामि, सः बैक्, मै बैक्, तस्य उपरि सः पादं स्थापयित्वा उपरि आरोहणं करोति। तादृशः मम पृष्ठः शिवस्य पाद न्यासेन पूतः, पवित्रः पृष्ठः, तदेव मम अनुग्रहः। अतः अहम् अनुग्रहं प्राप्तवान्। तादृशः अहं शिव अनुग्रहः प्राप्तः। वृषभस्यपि वर्णयति कविः। वृषभः श्वेतवर्णः। कीदृशश्वेतवर्णः इत्युक्ते कैलासगौरम्। गौरः इत्युक्ते श्वेतः, वैट्। कैलास इव गौरः। कः? वृषभः, नन्दी। इदानीं सिंहः किं वदति? सिंहः दिलीपं वदति, अहं कः इति भवान् जानातु, अहं शिवस्य सेवकः, मम नाम कुम्भोदरः, अहं निकुम्भस्य मित्रं। निकुम्भः अपि अत्र किङ्करः, निकुम्भस्य मित्रम्। अहं बहु पवित्रः। कारणं यदा शिवः तस्य नन्दिनः उपरि आरोहति, तदा मम पृष्ठस्य उपरि तस्य पादं स्थापयित्वा सः आरोहति।
अतः तस्य पादस्पर्शनेन मम पृष्ठः मम बैक् पवित्रः जातः। तादृश अनुग्रहं प्रसादं प्राप्तवान् अहं। नन्दिनः विषये अपि वदति। नन्दी कीदृशवर्णे अस्ति इत्युक्ते श्वेतवर्णे अस्ति। श्वेतवर्णः कीदृशश्वेतवर्णः इत्युक्ते कैलासः। कैलासः कीदृशश्वेतवर्णे अस्ति तादृशश्वेतवर्णः श्वेतवर्णे ऋषभः अस्ति इति वदति। अस्तु, इदानीं किञ्चित् प्रतिपदार्थं पश्यामः। गौरः इत्युक्ते शुभ्रः अथवा स्वेदः, वैट् इति अर्थे गौरः। अतः एव पार्वती गौरी। गौरी इत्युक्ते तस्य सा वैट् काम्प्लेक्षन्। आरुरुक्षुः, आरोढुम् इच्छुः इति अर्थे। आरुरुक्षुः इत्युक्ते आरोढुम् इच्छुः, यः आरोढुम् इच्छति सः। आरुह् सन्, अनन्तरम् इच्छार्थे सन् भवति। अतः आ एक उपसर्गः, रुह् धातुः, आरुह् सन् प्रत्ययः, अनन्तरं परे एक ऊ भवति। ऊ एक कृत् प्रत्ययः। अतः एव आरुरुक्षुः इति पदप्राप्तिः मिलति। पिपठिष्युः इति वदामः किल। पिपठिष्यति, पिपठिष्युः इति। पिपठिष्युः कथं भवति? तद् ऊ इति एक प्रत्ययः योजनेन, प्रत्यययोजनेन पिपठिष्युः भवति। तादृशमेव आरुरुक्षुः। सर्वं वयं सन् मध्ये वयं पठितवन्तः। रुह्, रुह् टु ग्रो, किन्तु अत्र उपसर्गः अस्ति इति कारणात् उपसर्गकारणात् आरुह् इत्युक्ते आरोहणं। ग्रो इति अर्थः न भवति, मौण्टिङ्ग् इति अर्थे भवति, आरोहणम् इति अर्थे भवति। किङ्करः, किङ्करः किं करोति इति किङ्करः विग्रहः। अथवा किञ्चित् किं करोति इति वयं वदामः, किन्तु व्याकरणदृष्ट्या पश्यामः चेत् किञ्चित् करोति इति किङ्करः इति कृदन्तपदम्। भृत्यः, दासः, परिचारकः, सेवकः सर्वं किङ्करः। शिवस्य सामान्यतया किङ्करः इत्युक्ते शिवस्य सेवकः, शिवस्य भृत्यः, शिवस्य दासः। अष्टमूर्तिः इत्युक्ते शिवः। शिवस्य अष्टमूर्तिः भवति, मूर्तयः भवन्ति। किम् इत्युक्ते पञ्चभूतानि, तदनन्तरं सूर्यः चन्द्रः सप्त, तदनन्तरं सोमयाजी, सोमयागं करोति सः। अतः अष्टमूर्तयः, पञ्चभूतानि। अत्र पृथ्वी, जलम्, आकाश, वायु, अग्नि सर्वं पञ्च। अस्तु, तद् सोमयाजी, सोमयागं करोति सः। अतः अष्टमूर्तयः, पञ्चभूतानि। अत्र पृथ्वी, जलम्, आकाश, वायु, अग्नि सर्वं पञ्च। अस्तु, तद् आवश्यकं नास्ति, किन्तु अष्टमूर्तिः इत्युक्ते शिवः इति अवगच्छामः चेत् पर्याप्तं। अतः नाम, नाम इत्युक्ते अत्र एक अव्ययं प्रसिद्धम् इति अर्थे नाम। अन्वयः, अन्वयः पुस्तके दत्तमस्ति। कैलासगौरं वृषम् आरुरुक्षोः अष्टमूर्तेः पादार्पणानुगृहपूतपृष्ठं निकुम्भमित्रं कुम्भोदरं नाम किङ्करं माम् अवेहि। माम् अवेहि, अवेहि माम् अवेहि। अवेहि समीपे मां भवति चेत् किञ्चित् सम्यक् भवति इति किञ्चित् परिवर्तनं कृतवान्, तावदेव। अहं पठामि, भवन्तः शृण्वन्तु। तात्पर्यं, सिंहः कथयति, अहं न सामान्यसिंहः, मम नाम कुम्भोदरः। अहं शिवकिङ्करस्य निकुम्भस्य मित्रम्। यदा ईश्वरः वृषभवाहनम् आरोढुम् इच्छति तदा मम पृष्ठस्य उपरि पादं निक्षिप्य ततः आरोहति। एवं मम पृष्ठं पवित्रम्।
अहं शिवस्य किङ्करः अस्मि इति तात्पर्यम्। अत्र किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् पृच्छतु। अनन्तरं वयम् अन्वयरचनां कुर्मः, तदा इतोपि स्पष्टं भवति। किमपि एक पदविषये अर्थः सम्यक् न अवगतम् इति अस्ति चेत् पृच्छतु, नो चेत् वयम् अग्रे अन्वयरचनां कुर्मः, तदा इतोपि स्पष्टं भवति। अवेहि, अवेहि मध्यमपुरुषः, लोट् प्रेरणा, इन् धातु एति इति भवति किल, पठितवन्तः। अत्र मध्यमपुरुषे लोट् मध्ये एहि इति रूपम्। अव उपसर्गः, अवयेहि अवेहि भवति। कारणम् अत्र वृद्धिः न भवति। अवयेहि अवेहि एव भवति, तदेव। अव एक उपसर्गः, अनन्तरम् इन् धातु। अस्तु, अवेहि मध्यमपुरुषे अस्ति। त्वं, त्वम् अत्र न उक्तम् अस्ति, अध्याहृतं। त्वम् अवेहि। अन्यरीत्या वयं वदामः चेत्, अस्माकं भाषायां वदामः चेत् भवान् जानातु। अनन्तरं कम् अवेहि, माम् अवेहि, अहं कीदृशः इति भवान् जानातु। किं वदति? कीदृशं मां? निकुम्भमित्रम्। अहं निकुम्भमित्रं, निकुम्भस्य मित्रं। निकुम्भः सः अपि अत्र शिवस्य किङ्करः। कुम्भोदरः। मम नाम पुनः कीदृशम्, अथवा भवान् अहं कीदृशः, अहं किङ्करः। अत्र द्वितीयाविभक्ति अस्ति इति कारणात् पुनः कीदृशम् इति प्रश्नं पृच्छामः। किङ्करं, कस्य किङ्करम्? अष्टमूर्तेः किङ्करम्। कीदृशस्य अष्टमूर्तेः? आरुरुक्षोः, आरुरुक्षोः अष्टमूर्तेः। कम् आरुरुक्षोः? वृषम् आरुरुक्षोः। कीदृशं वृषम्? कैलासगौरं वृषम् आरुरुक्षोः अष्टमूर्तेः किङ्करम्। अनन्तरं निकुम्भमित्रं, कुम्भोदरं नाम अहम् इति भवान् जानातु। अनन्तरं पुनः अहं कीदृशं, मम स्वस्य विषये पुनः वदति सः। पादार्पणानुग्रहपूतपृष्ठं। कस्य पादार्पणं? शिवस्य अष्टमूर्तेः पादार्पणानुग्रहपूतपृष्ठं। मम पृष्ठं पूतम् इति कारणात्, मम पृष्ठः पूतः इति कारणात् अहं पूतः, अहं पवित्रः। अनन्तरम् अहं शिवस्य किङ्करः, अतः अहं सामान्य सिंह इति न चिन्तयतु इति सः वदति। अत्र किमपि सन्देहः अस्ति वा? इदानीं पदविश्लेषणं कुर्मः। कैलासगौरं, कैलासगौर इति प्रातिपदिकम्। अकारान्तः पुल्लिङ्गः, द्वितीयाविभक्ति एकवचनं। तेन कारणेन पुल्लिङ्गः। एतत् पदं वृषम् इति पदस्य विशेषणं। वृषः अथवा वृषभः समानार्थः, पुल्लिङ्गः, अतः एतत् पदमपि पुल्लिङ्गपदम्। अनन्तरं द्वितीयपदं वृषं, वृष प्रातिपदिकम्। अकारान्तः पुल्लिङ्गः वृषशब्दः, द्वितीयाविभक्ति एकवचनं। प्रातिपदिकम् आरुरुक्षु। उकारान्तः आरुरुक्षु शब्दः, पुल्लिङ्गः, षष्ठी एकवचनम्।
अनन्तरं पादार्पणानुग्रहपूतपृष्ठम् एतदपि पुल्लिङ्गपदं कारणं सिंहस्य विशेषणं पादार्पणानुग्रहपूतपृष्ठ अकारान्त पुल्लिङ्गशब्दः द्वितीया विभक्ति एकवचनम् अनन्तरम् अवेहि अव एक उपसर्गः इण् धातोः परस्मैपदी इण् परस्मैपदी लोट् प्रेरणा मध्यमपुरुष एकवचनम् अव प्लस् एहि अवेहि इति सन्धि किन्तु अत्र अवैहि न भवति अवेहि भवति कारणं पररूपसन्धि माम् अस्मदि शब्दः दकारान्तः अस्मदि शब्दः त्रिषु लिङ्गेषु समानः अत्र द्वितीया विभक्ति एकवचनम् किङ्करं किङ्करशब्दः अकारान्तः पुल्लिङ्गः किङ्करशब्दः द्वितीया विभक्ति एकवचनम् अष्टमूर्तेः अष्टमूर्ति प्रातिपदिकम् इकारान्तः पुल्लिङ्गः अष्टमूर्तिशब्दः अष्टमूर्तेः षष्ठी एकवचनम् कुम्भोदरं कुम्भोदर अकारान्तः पुल्लिङ्गः कुम्भोदरशब्दः द्वितीया विभक्ति एकवचनम् नाम अत्र अव्ययं नाम अव्ययं नाम इति पदमपि अस्ति वयं जानीमः भवतः नाम किम् इति पृच्छामः अत्र अव्ययम् अनन्तरं निकुम्भमित्रम् अत्र मित्रम् इति स्वीकरोति चेत् अकारान्तः नपुंसकलिङ्गः निकुम्भमित्रशब्दः द्वितीया विभक्ति एकवचनम् इति वक्तुं शक्नुमः अत्र एतद् निकुम्भमित्रं मित्रः निकुम्भमित्रः इति वयं स्वीकुर्मः चेत् बहुव्रीहि अतः तदा किं भवति अकारान्तः पुल्लिङ्गः निकुम्भमित्रशब्दः द्वितीया विभक्ति एकवचनम् इदानीम् उक्तवान् एतत् पदं पुल्लिङ्गे अपि भवितुम् अर्हति अनन्तरं नपुंसकलिङ्गे अपि भवितुम् अर्हति इति एतत् कथं साध्यम् इत्युक्ते एतत् अस्माकं हस्ते अस्ति एतस्य विग्रहं वयं तत्पुरुष इव कुर्मः चेत् तत्र नपुंसकलिङ्गे भवति एतत् पदं बहुव्रीहि इति वयं विग्रहवाक्यं लिखामः चेत् तद् पुल्लिङ्गे भवति यदा वयं समस्तपदं पश्यामः तदा वयम् अवगन्तुं शक्नुमः अत्र पुस्तके एतद् बहुव्रीहि इति स्वीकृतं निकुम्भः मित्रं यस्य सः इति अत्र विग्रहः लिखितः अस्ति इति अहं चिन्तयामि निकुम्भः मित्रं यस्य सः अतः बहुव्रीहि इति अत्र स्वीकृतम् अत्र बहुव्रीहि अपि भवितुम् अर्हति तत्पुरुषः अपि भवितुम् अर्हति तत् कथम् इति वयं पश्यामः अत्र किमपि सन्देहः अस्ति वा सन्देहः नास्ति चेत् वयं समासं पठामः समासविषये किम् इति वयं पश्यामः समासः कैलासगौरं कैलासः इव गौरः कैलासगौरः कैलासः इव गौरः अत्र एक उपमानमस्ति यत् कर्मधारय उपमानपूर्वपद कर्मधारयः अत्र द्वयमपि समानविभक्ति मध्ये अस्ति प्रथमाविभक्ति मध्ये अस्ति एतद् एकस्य एतद् कर्मधारयः कारणं कर्मधारेपि एक तत्पुरुषः उत्तरपदार्थप्राधान्यम् अतः एतद् कैलासगौरपदम् अन्यत्र अर्थं न अन्वेति
बहुव्रीहिः भवति चेत् अर्थः अन्यत्र गच्छति। अत्र पदे विद्यमान अर्थे न भवति, अर्थम् अन्यत्र गच्छति। पीताम्बरम् इति वदामः चेत् विष्णुं प्रति गच्छति। तद् पीतमध्ये न तिष्ठति, अम्बरमध्ये न तिष्ठति, तद् विष्णुं प्रति गच्छति इति कारणात् तद् बहुव्रीहिः। पीताम्बरः इति वदामः। यद्यपि अम्बरं पुंसलिङ्गपदं, पीताम्बरं यस्य सः पीताम्बरः इति गच्छति, अन्यत्र गच्छति। अत्र कैलासगौरं मध्ये वृषभः तादृशं वैट् इति एव वदति। अत्र गौर एव अत्र प्राधान्यम्, उत्तरपदप्राधान्यम् इति कारणात् एतत् तत्पुरुषः। अनन्तरं समानविभक्ति मध्ये अस्ति इति कारणात् कर्मधारय, कर्मधारये अपि एकः तत्पुरुषः, कर्मधारये अपि उत्तरपदप्राधान्यमेव। अस्तु, अनन्तरं द्वितीयाविभक्ति एकवचनम् इति सूचयितुं पुनः एतद् पुल्लिङ्गपदम् इति कारणात् तम् इति वयं लिखित्वा कैलासगौरम् इति पदप्राप्तिः। अस्तु, पादार्पणानुग्रहपूतपृष्ठम् इति पदमस्ति श्लोके। अत्र मालावत् पाद अस्ति, अर्पण अस्ति, अनुग्रह अस्ति, पूत अस्ति, पृष्ठ अस्ति, बहु पदानि सन्ति। अतः मालावत् वयं रचयामः, सुलभविषयः एव। पादयोः अत्र एक उत्तङ्गदोषः अस्ति। पादयोः अर्पणं पादार्पणं, षष्ठी तत्पुरुषः। पादार्पणमेव अनुग्रहः, कर्मधारयः। अवधारणा पूर्वपद कर्मधारयः, तदेव अनुग्रहः। पादार्पणानुग्रहः तावत्पर्यन्तं वयम् आगतवन्तः। अनन्तरं पादार्पणानुग्रहेण पूतम्। इदानीं पादार्पणानुग्रहः जातः, तेन पूतं। पादार्पणानुग्रहेण पूतं, पादार्पणानुग्रहपूतं, तद् तृतीया तत्पुरुषः। अनन्तरं पृष्ठमपि अस्ति। अतः कथं वयं योजयामः? पादार्पणानुग्रहपूतं पृष्ठं यस्य सः। इदानीं पश्यतु, यस्य सः एतद् पुल्लिङ्गपदमिति वयम् आनीतवन्तः। पादार्पणानुग्रहपूतं पृष्ठं यस्य सः, पादार्पणानुग्रहपूतपृष्ठः बहुव्रीहिः। पूतपृष्ठः सिंहः अथवा पूतपृष्ठः किङ्करः। अनन्तरम् अत्र द्वितीयविभक्ति एकवचनम् इति कारणात् कमा कृत्वा तम्। अतः पादयोः अर्पणं पादार्पणं। पादार्पणम् इत्युक्ते कस्य? अष्टमूर्तेः शिवस्य पादार्पणं। पाद अर्पणम् इत्युक्ते न्यासः। तस्य पृष्ठभागे सः शिवः पादं स्थापयति, तदेव अनुग्रहः। पाद स्थापनमेव सामान्येन शिवस्य पादस्पर्शनं मम पृष्ठस्य उपरि भवति इति एव मम अनुग्रहः। तेन किं जातः? मम पृष्ठः पवित्रं जातम् अथवा पवित्रः जातः, अहं पवित्रः अभवम्। अतः तादृशः इति तस्य विषये वदति। अस्तु, अनन्तरम् अन्येकपदमस्ति अष्टमूर्तेः। अष्टमूर्तिः, अष्टमूर्तयः यस्य सः अष्टमूर्तिः बहुव्रीहिः। शिवः अष्टमूर्तिः शिवः। अत्र पुनः अष्टन् संख्या, अष्ट नित्य बहुवचनं, रूपद्वयं भवति। अष्ट इति एक रूपम्, अष्टौ इति एक रूपं, रूपद्वयं भवति तत्र। अष्टन् प्रातिपदिकस्य बहुवचनरूपं प्रथमाविभक्ति मध्ये। अतः अष्ट स्वीकरोतु अथवा अष्टौ स्वीकरोतु, समानः। अतः एव अहं द्वयमपि दर्शितवान्। अष्टमूर्तेः यस्य सः अष्टमूर्तिः अथवा अष्टौ मूर्तयः यस्य सः अष्टमूर्तिः। अष्ट अनन्तरम् अष्टौ समान अर्थे भवति, द्वयमपि प्रथमाविभक्ति बहुवचनं। कारणं एतत् सर्वं नित्यबहुवचनं। 9-10 नित्यबहुवचनम्। अनन्तरं
तस्य षष्ठी अस्ति इति कारणात् पुल्लिङ्गपदम् इति कारणात् तस्य अष्टमूर्तिः तस्य अष्टमूर्तेः। अनन्तरं कुम्भोदरं कुम्भः इव उदरं यस्य सः कुम्भोदरः। कुम्भः एक उपमानम् उपमानपदम् इति कारणात् उपमानपूर्वपद बहुव्रीहि यस्य सः तस्य उदरं कुम्भः इव अस्ति इति कारणात् कुम्भोदरः। यद्यपि नामपदं सामान्यतया नामपदस्य सर्वं समस्तपदं सर्वं सामान्यतया न भवति, किन्तु अर्थवृत्त अस्ति चेत् तत्र कर्तुं शक्नुमः कुर्मः एव। तेन कारणेन कुम्भोदरः इति नाम अत्र अस्ति इति कारणात् तस्य उदरः बृहत् अस्ति। इदानीं सः सिंहः नन्दिनीं खादितुम् इच्छति इति अर्थे बृहत् उदरम् इति कारणात्। अस्तु, निकुम्भमित्रं निकुम्भः मित्रं यस्य सः निकुम्भमित्रः बहुव्रीहि। निकुम्भमित्रः तं निकुम्भमित्रम् अथवा अत्र बहुव्रीहि न आवश्यकं, तद् वयं तत्पुरुष षष्ठी तत्पुरुषरूपमपि वक्तुं शक्नुमः। निकुम्भस्य मित्रं निकुम्भमित्रं तद् द्वितीयाविभक्ति इति सूचयितुं तत् इदानीं किमर्थं तत् द्वितीयाविभक्ति सूचयति। तत् तेतानि इति भवति किल। अतः केवलं प्रथमा व्यक्ति भवति चेत् निकुम्भस्य मित्रं निकुम्भमित्रम् इति वयं लिखामः, किन्तु अत्र एतस्य स्थानं द्वितीयाविभक्ति श्लोके। अतः द्वितीयाविभक्ति इति सूचयितुं वयं कमा कृत्वा तत् इति लिखामः। अतः द्वयमपि समान अर्थे भवति। अतः अस्माकम् इच्छा बहुव्रीहि करणीयं चेत् पुल्लिङ्गपदं भवति। अस्माकम् इच्छा षष्ठी तत्पुरुषः इति विग्रहवाक्यं लिखामः चेत् तद् नपुंसकलिङ्गं भवति। अतः यदा वयं पदविश्लेषणं कुर्मः तस्मिन् समये एव अस्माकं मनसि एतद् दृढता भवतु, बहुव्रीहि वा अथवा षष्ठी तत्पुरुषः वा इति। तत्पुरुषः भवति चेत् तत्र मित्रम् एव तिष्ठति, नपुंसकलिङ्गे तिष्ठति। बहुव्रीहि भवति चेत् तत्र मित्रः इति पदं भवति। कारणम् अत्र सिंहः अत्र मित्र नपुंसकलिङ्गं न भवितुम् अर्हति। कारणं यत् विशेष्य भावः अस्ति इति कारणात् पुल्लिङ्गरूपं स्वीकरोति। अतः मित्रः इति अत्र भवति, निकुम्भमित्रः इति भवति। अत्र किमपि सन्देहः अस्ति वा? अनन्तरम् अत्र पश्यामः चेत् कैलासगौरं वृषभारुरुक्षोः पादार्पणानुग्रहपूतपृष्ठम् अवेगिमां किङ्करमष्टमूर्तेः कुम्भोदरं नाम निकुम्भमित्रं। सर्वं कुम्भ निकुम्भ किमपि चेकानुप्रासः अस्ति। अनन्तरम् अनुप्रासः अस्ति। पश्यामः चेत् पकारः सर्वं भवन्तः एकवारं पश्यन्ति चेत् बहुवारं कुम्भ निकुम्भ अस्तु अनुप्रासः अस्ति, चेकानुप्रासः अपि अस्ति, अनुप्रासः अस्ति। अन्ये किमपि अर्थालङ्कारः नास्ति। अनन्तरम् अत्र वृत्तं पश्यामः चेत् कैलासगौरं कै दीर्घ इति कारणात् गुरुसंज्ञां प्राप्नोति इति कारणात् इन्द्रवज्र। कैलासगौरं वृषमारुरुक्षोः पादार्पण पुनः दीर्घ इति कारणात् गुरुसंज्ञा इति कारणात् द्वितीयपादः अपि इन्द्रवज्र। अवेहिमाम् अत्र ह्रस्वः इति कारणात् लघुसंज्ञा, लघु एव। अनन्तरम् अत्र किमपि संयुक्ताक्षरं नास्ति इति कारणात् एक लघु अत्र लघुसंज्ञा इति कारणात् उपेन्द्रवज्र। अनन्तरं कुम्भोदरं कुम्भ यद्यपि कु ह्रस्व परे एक संयुक्ताक्षरम् अस्ति इति कारणात् गुरुसंज्ञां प्राप्नोति। अतः इन्द्रवज्र। अत्र इन्द्रवज्र उपेन्द्रवज्र इन्द्रवज्र मिश्रणम्, अतः उपजाति। इदानीं पश्यतु, अस्माकं यदि छन्दनिमित्तम् इन्द्रवज्र उपेन्द्रवज्र मध्ये अभ्यासं कर्तुं
ईदृशश्लोकाः पर्याप्ताः। अत्र एकैकपादम् अत्र तेन कारणेन अहं दर्शितवान् अपि अस्ति। प्रथमपादं स्वीकरोतु, अत्र लघुगुरुसंज्ञां स्थापयतु, अनन्तरं गणनां करोतु, तद् कीदृशगणे भवति इति पश्यतु। एतत् सर्वं करोति चेत् बहु सुलभाय भवति। उपेन्द्रवज्र, अतः इन्द्रवज्र, उपेन्द्रवज्र, इन्द्रवज्र द्विवारं त्रिवारम् ईदृशं भवन्तः कृत्वा तत्र गण उपरि कीदृशगणः इति लिखति चेत् निश्चयेन दृढीकरणं भवति एव। अस्तु, किमपि सन्देहः अस्ति वा? सन्देहः अस्ति चेत् पृच्छतु। महोदय, पादार्पणानुग्रहपूतपृष्ठं मध्ये अन्तिमविग्रहवाक्यं किं महोदय? किं लास्ट சொன்னது பாதார்ப்பணானுகிரகேண பூதம் திருத்தியா, அதுக்கப்புறம் கடைசியில ஒண்ணு சொன்ன தெரியுமா? பாதார்ப்பணானுகிரகம் பூதம் பிருஷ்டமா எஸ்ய சக. इदानीं एकनिमिषं, पादार्पणानुग्रहपूतं पर्यन्तं मया आगतवन्तः। पादार्पणानुग्रहपूत अत्र तावत् दूरं वयम् आगतवन्तः तृतीया तत्पुरुषमध्ये। इदानीं पृष्ठ इति एक अस्ति पदं, तद् योजनीयम्। अतः तद् पृष्ठं कथं योजयामि इत्युक्ते बहुव्रीहि इति तत्र सूचना अपि भवति। अतः पादार्पणानुग्रहपूतं पृष्ठं यस्य सः, तत्पदं किं भवति? पादार्पणानुग्रहपूतपृष्ठः इति पदं मिलति बहुव्रीहि। किन्तु अत्र पदं तु पादार्पणानुग्रहपूतपृष्ठं द्वितीयविभक्ति मध्ये अस्ति। अतः वयं किं कुर्मः? पादार्पणानुग्रहपूतपृष्ठः कमा तम् इति लिखामः। एतत् अहं प्रेषयामि अद्यैव, तदा पुनः एकवारं पठति चेत् सम्यक् भवति। इदानीं स्पष्टं जातं वा? नो चेत् पुनः पृच्छतु। पादार्पणानुग्रहं पूतं पृष्ठं यस्य सः। इल्ल गृहम् अत्र पुनः अनुस्वारः न भवति किल? पादार्पणानुग्रहपूतम्। अस्तु अस्तु, पुरुञ्जितु महोदय। आपका वॉइस मैसेज सुना मैं, मृगेंद्रगामी के बारे में। जस्ट आई वांट टू हैव वन स्मॉल क्लैरिफिकेशन। मृगेंद्र इव गच्छति उपपद समासः, that's what you have explained. मृगेंद्र इव गच्छति कर्म उपमान पूर्वपद कर्मधारिया ये वरलामा? न न न, यदा विग्रहवाक्ये क्रियापदं भवति चेत् तद् उपपदसमासः एव। क्रियापदम् आगत्य उपपदसमासः न, यद् विग्रहवाक्ये क्रियापदं भवति किल? सिंह इव गच्छति, मृगेन्द्रः इव गच्छति इति यदा विग्रहवाक्ये एक एतद् भवति चेत्, क्रियापदं भवति चेत् तद् उपपदसमासः एव। कर्मधारय मध्ये विग्रहवाक्ये क्रियापदं न भवति, एकविषयः। द्वितीयविषयः, यदा उपपदसमासः वयं कुर्मः तद् समस्तपदं किं भवति इत्युक्ते एकं कृदन्तं भवति। तद् कृदन्तपदस्य एव अत्र तत् समस्तपदं कृदन्तं भवति। गामिन्, मृगेन्द्रगामिन् पदमेव मृगेन्द्रगामी। मृगेन्द्रगामी तस्य विग्रहं मृगेन्द्र इव गच्छति इति मृगेन्द्रगामी इति वयं वदामः। किन्तु मृगेन्द्रगामी कुतः आगतं? मृगेन्द्र प्लस् निनि इति एक प्रत्ययः। तद् निनि अस्मिन् अथवा अस्य अस्ति इति निनि प्रत्ययः। अतः तद् मृगेन्द्रगामिन् इति निनि इत्युक्ते इन् इति एव अवशिष्टः। मृगेन्द्रगामिन् रोगिन् इति भवति, इन्नन्तः प्रातिपदिकं। तद् इन्नन्तः प्रातिपदिकं पुल्लिङ्गे किं भवति? पूर्वविद्यमानस्वरस्य दीर्घं कारयति। रोगिन् गुणिन्, गुणिन् गुणी, रोगिन् रोगी, तादृशं भवति। शास्त्रिन् शास्त्री,
किन्तु तद् नपुंसकलिङ्गे किं भवति, नकारस्य लोपः भवति, पूर्वं किमपि न भवति। अतः एव ब्रह्मन् ब्रह्म एव भवति नपुंसकलिङ्गे। समान ब्रह्मन् पुल्लिङ्गे भवति चेत् ब्रह्मा भवति। अतः पूर्वविद्यमान ह्रस्व अकारः दीर्घः भवति। स्पष्टं वा? ये सर्वं वयं पठितवन्तः एव। पुनस्मारणरीत्या पुनः पुस्तकं स्वीकृत्य पठतु। अस्तु अस्तु। अन्य किमपि सन्देहः अस्ति वा? शास्त्रं जानाति इति शास्त्री, अनन्तरं शास्त्री वर्यः इति शास्त्री च सः वर्यः च श्रेष्ठः च इति अर्थे। कर्मधारयः समानाधिकरण बहुव्रीः। बहुव्रीः वा कुत्र? तत्र कर्मधारयः समानाधिकरण कर्मधारयः। आम् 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 आम्। कर्मधारय इत्युक्ते एव समानाधिकरण इति एव भवति। कर्मधारयः शास्त्रेषु वर्यः पोटाक सप्तमी तत्पुरुषन् पोडलामा? शास्त्रेषु वर्यः शास्त्रवर्यः, शास्त्री न भवति शास्त्रवर्यः, सप्तमी तत्पुरुष। शास्त्रेषु वर्यः शास्त्रवर्यः, शास्त्री न भवति शास्त्रवर्यः भवति। इकारः न श्रूयते। स्पष्टं? तदा तद् तत्पुरुषः सप्तमी तत्पुरुषः, शास्त्रेषु वर्यः शास्त्रवर्यः। एकैकपदस्य एकरीत्या विग्रहवाक्यं भवति। இன்னொன்னு இருக்கு சார், ஷர்மா इति वर्यः, शर्म वर्यः। कः सन्देहः अत्र वदतु? शर्मा इति वर्यः வந்து संभावना पूर्व पद தானே போடணும்? सः संभावना पूर्वपद कदा भवति? देयर मस्ट बी ए क्लास, जातिवाचकं भवितव्यं किल। जाति अनन्तरं व्यक्ति भवति चेत् तत् संभावना पूर्वपद। आम्रः इति वृक्षः आम्रवृक्षः, अत्र देयर मस्ट बी ए जाति क्लास and then there must be a individual, तदा एव संभावना कर्मधारयः भवति। वर्यः, what is the meaning of वर्यः? वर्यः इत्युक्ते श्रेष्ठः इत्यर्थे भवति। Okay, so शर्मा वर्यः means it is which samasa sir? It will come under which samasa? कर्मधारे एव स्वीकरोतु, सः शर्मा च वर्यः च इति स्वीकरोतु। ओके, शर्मा च असौ वर्यः च। अत्र एव अहम् उक्तवान् किल, एतद् कर्म तत्पुरुषः इति स्वीकर्तुं शक्नोति, मित्रं निकुम्बमित्रम्, अथवा एतद् बहुव्रीहि इत्यपि स्वीकर्तुं शक्नोति। कथं वयं लिखामः, कथं वयं विग्रहवाक्यं लिखामः, तत्र एव तद् पुल्लिङ्गपदं वा अथवा नपुंसकलिङ्गपदं वा इति भवति। द्वयमपि अत्र युज्यते, कारणं भाषा। अन्य किमपि सन्देहः अस्ति वा? अस्मिन् श्लोके यत् वयं पठितवन्तः तत्र किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु। अन्यस्य कस्यापि सन्देहः अस्ति वा? नास्ति चेत् वयं शान्तिमन्त्रं वदामः वा? अस्तु, कोऽपि अथवा कापि शान्तिमन्त्रं वदति वा? सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। श्री गुरुभ्यो नमः। हरिः